षोडशोऽध्यायः पुरुषोत्तमयोगः। श्रीभगवानुवाच ऊर्ध्वमूलमधःशाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य कर्माणि यस्तं वेद स वेदवित्। अधश्चोर्ध्वं प्रसृता तस्य शाखा उदा प्रवृद्धा विषयप्रवाला। अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह ततोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा। अश्वत्थमेनं सुविरूढमूलम् असंरक्ष्येण दृढेन चित्वा तदपदं तत्परिमार्जितव्यम् यस्मिन् गताः विवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये। यतः प्रवृत्तिः प्रसृता पुराणी निर्माणमोहाजितसंस्वदोषा अद्यामनित्यः विनिवृत्तकामा द्वन्द्वैर्विमुक्ताः सुखदुःखसंज्ञैः पश्यन्ति मूढाः पदमव्ययं तत् न तद्भासयते सूर्यः न शशाङ्को न पावकः।